दैघवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा धनुरघोरापापकाशिनीतासन्वासन्दमया गिरिशन्ताभिचाकशीहीरामिगुं गिरिशन्तहस्ते बिभर्खस्तवे शिवाङ्गीतित्रतां गुरुमाङ्ग्रीः पुरुषं जगदा शिवेन प्रतिसत्त्वा गिरिसाच्छवदामसि यथा नः सर्पं जगदा यक्ष्मं सुमन अषदाध्यवोताधिवक्ता प्रथमो दैव्यो विकका अहिंश्च सर्वाञ्जं भयन् सर्वांश्च जातु धान्यो धराचैः परासुवा असौजस्ताम्रो अरुडौतभ्रुः सुमङ्गलः चेचैनग्नोद्राः वितो दिक्षुश्रीताः सहस्रशो वैघांहेड एमहे असौजो बह्वतिनीलग्रीवो विलोहितः उदैनङ्गुव आदिस्रन्नादिस्रन्नुदार्जः सरषटो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीनुके अथो ते अस्यासद्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चधन्वांस्त्वमुभयोराज्ञोर्ध्यमाजास्यतेस्तैघवः परादभगवब्बवाभ्यन्धनुः कावर्दिनोऽपिशल्यो बाढवान् उदा अनेशन्सिदा इग आभुर्यनिखङ्गतिः जातेः तन्मि दृष्टमहस्ते बभुब्बते धनुः तयास्मान् विश्वतस्त्वामाक्ष्मया परिभुजा परिते धन्वनो हेतिर्स्मन् मृडक्तुपशुतः अतो जयगुतिस्तवारेऽस्मन्निधेहितं मा अवतति धनुष्भग्ं सहस्राक्षशते गोदे निषुर्जशल्यानं मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यन्तवधन्वने मानो मान्तमुदमानो अर्भगं मान उक्षन्तमुदमानोक्षितं मा मानवधीः वितरं मोदमातरं मानः प्रियस्तन्वरुद्रडीरिहः मानस्तोकेतनहे मान आयुगिमानो गोघुमानो स्वे कुरीरिकः मानववीरान् ऋतुभामिनामहे नमो हिरण्यवाहवेशेनान्ये दिशं जवदहे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदहे नमो नमः सुकुञ्जराद्विगीमदेवधीनां ददहे नमो नमो हरिकेशायो भीतिने विष्टानां वदहे नमो नमो मुलुजाव्याधिनेनानां वदहे नमो नमो भवति हेत्ये जगतां वदहे नमो नमो रुद्रायातदायिने क्षेत्राणां वदहे नमो नमः सूताय हन्तिब्बनानां वदहे नमो नमो रोहितास्तपदये भिक्षाणां वदहे नमो नमो भुवन्तहिब्बारिपुष्कदायौ गदीनां वदहे नमो नमो मन्त्रिणिब्बाणिजाय क्षाणां वदहे नमो नमो चेद्घोकाय क्रन्दयते पत्तीनां वदहे नमो नमः कृत्स्नादयाधावते कृतनां वदहे नमो नमः सहमानायन व्याधिनाव्याधिनीनां वदहे नमो नमो निगङ्गडे कौवास्तेनानां वदहे नमो नमो निचेरवे परिचरायारण्यानां वदहे नमो नमो वञ्चते परिवञ्चते स्थायूनां वदहे नमो नमो निगङ्गिड इगुदिमते स्कृणां वदहे नमो नमः श्रीकाभ्यो जिघाग्भ्यो वदहे नमो नमो सिंहभ्यो नक्तन्तर्भ्यो विक्रेन्दानां वदहे नमः नमो षडीखडे गिरिचराय कुलञ्जानां वदहे नमो नम इगुद्भ्यो धन्वाय पिसवो नमो नम आधन्वानेभ्यः प्रतिधानेभ्यो नमो नम आयच्छद्भ्यो सद्वश्चवो नमो नमो विश्रेभ्यो विद्युद्वश्चवो नमो नमः सवद्भ्यो जागद्वश्चवो नमो नमः शयानेभ्य आसीनेभ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्वश्चवो नमो नमः सभाभ्यः सभापतिविषवो नमो नमो स्वेभ्यो शपतिविषवो नमो नमो आभ्याधिनेभ्यो विविधयन्तिविषवो नमो नम उगडा यस्त्रिंहतिविषवो नमो नमो गणेभ्यो गणपतिविषवो नमो नमो भ्रातेभ्यो भ्रातपतिविषवो नमो नमो कृषेभ्यो कृषपतिविषवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यः नमो नमः सेनाभ्यः सेनानिभ्यः नमो नमो रथभ्यो रथेभ्यः नमो नमः क्षत्रुभ्यः सिंहगृहीतेभ्यः नमो नमो महद्भ्योर्भगेभ्यः नमः नमस्तक्षभ्योधकारेभ्यः नमो नमः कुलालेभ्यः कर्मारेभ्यः नमो नमो निघातेभ्यः विनिष्टेभ्यः नमो नमो शनिभ्यो मृगाभ्यः नमो नमः सुभ्यः सुपतिभ्यः नमो नमो भवाय च रुद्राय नमः शुभाय च पशुपतये च नमो नीलग्रीवा यचश्रीकण्ठा च नमः कवृतिने सुवितकेजा च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सुविष्टाय च नमो मीनुष्टमाय च कुमते च नमो शिवाय भावना।